नमस्कारः। वागर्थविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीगुरुभ्यो नमो नमः। अहं डॉक्टर राहुल मण्डलः, वङ्गप्रदेशवास्तव्यः। अहं कल्याणी विश्वविद्यालये पञ्चदश उत्तरद्विसहस्रतमे वर्षे शास्त्रीकक्षाम् उत्तीर्य अत्रैव सप्तदश उत्तरद्विसहस्रतमे वर्षे साहित्यविभागे आचार्य इति कक्षां समापितवान्। ततश्च तिरुपतिस्थ राष्ट्रियसंस्कृतविश्वविद्यालयात् एकविंशति अधिक द्विसहस्रतमे वर्षे साहित्यशास्त्रे पण्डितताराचरणभट्टाचार्य प्रणीतस्य भारतवसुन्धरा काव्यस्य साहित्यिकम् अध्ययनम् इति विषयम् आश्रित्य विशिष्टाचार्यः एम्.फिल् इति उपाधिं लब्ध्वा तस्मात् एव विश्वविद्यालयात् षड्विंशति अधिक द्विसहस्रतमे वर्षे साहित्यशास्त्रे डॉक्टर राधेश्याम गंगवार प्रणीतस्य श्रद्धानन्दचरितमहाकाव्यस्य काव्यशास्त्रीयम् अध्ययनम् इति शीर्षकम् आश्रित्य विद्यावारिधि इति उपाधिम् अलभत। साम्प्रतम् अहं मुन्सिलाल् मण्डल बिहारराज्यस्य मुन्सिलाल् मण्डल उच्चविद्यालये संस्कृतशिक्षकरूपेण कार्यरत अस्मि। अधुना अहं भवतां पुरस्तात् आचार्य मम्मट विरचितस्य काव्यप्रकाशग्रन्थस्य प्रथम उल्लासस्य काव्यप्रयोजनम् इति विषयम् उपस्थापयितुम् इच्छामि। आचार्य मम्मटः काव्यलक्षणात् प्रागेव काव्यप्रयोजनं प्रस्तौति। शास्त्ररचनापरम्परायां शास्त्रादौ अनुबन्धचतुष्टयं प्रदातव्यं, येन पाठकः तत् शास्त्रं प्रति स्वाभिरुचिं प्रकटयेत्। अनुबन्धचतुष्टयं यथा विषयः, अधिकारी, सम्बन्धः, प्रयोजनं च। मङ्गलवाक्य एव कविभारतीरूप विषयः। तत्र आग्रही अधिकारी, प्रतिपाद्य प्रतिपादक सम्बन्धश्च विचारिता, प्रयोजनम् अनुद्दिश्य सम्बन्ध अपि प्रवर्तते इति अभियुक्त युक्तिरपि काव्यप्रयोजन उत्थापनस्य हेतुर्भवति। यदि वा काव्यप्रकाशः न काव्यं काव्यशास्त्रमिदं भवति, तथापि काव्यफलनेव अस्यापि काव्यप्रयोजनस्य फलं कथयितुं काव्यप्रयोजनम् आह। काव्यं यशसे अर्थकृते व्यवहारविदे शिवतरक्षतये सद्यः परिनिर्वृतये कान्तासंहिततयोपदेशयुजे। अत्र श्लोके ग्रन्थप्रयोजनम् उच्यते। काव्यस्य षट् प्रयोजनानि सन्ति: यशलाभः, अर्थलाभः, आचारज्ञानवृद्धिः, अमङ्गलविनाशः, रसानन्दलाभः, कान्त इव उपदेशप्रदानम्। काव्यस्य प्रथमं प्रयोजनं यशसे। कालिदासादीनाम् इव यशः, अर्थात् काव्ये यशस्विनः कालिदास, दण्डी, भारवी, बाणभट्ट प्रभृतयः। काव्यस्य द्वितीयप्रयोजनम् अर्थकृते, अर्थात् श्रीहर्षादीर्धावकादीनाम् इव धनम्, अर्थात् काव्यमार्गेण अर्थप्राप्तिः। धावकः रत्नावली नाटिकां श्रीहर्ष नृपति नाम्ना विलिख्य बहुधनं प्राप्तवान्। तथा च नैषधीयचरितं विलिख्य श्रीहर्षधावकः माघवैशाखशिशुपालवधस्य रचयिता भोजात् भोजप्रबन्धकारिणः बहुधनम् अवापुः। काव्यस्य तृतीयं प्रयोजनं व्यवहारविधे। राजनीतिगतचित्त आचारपरिज्ञानम्, अर्थात् काव्यात् व्यवहारज्ञानं। राज्ञी, सचिव, गुरु, मुनि प्रभृतिषु गुरुजनेषु कीदृशः व्यवहारः करणीयः, कनिष्ठेषु च कीदृशः व्यवहारः करणीयः, तज्ज्ञानं काव्यात् प्राप्यते। यथा पुराणे बलिवधादौ अनुचिताचार निबन्धनं, महावीरचरितादौ च तस्यैव औचित्येन निबन्धनं। काव्यस्य चतुर्थं प्रयोजनं सेवेतरक्षतये। आदित्यादेर्मयूरादीनाम् इव अनर्थनिवारणम्, अर्थात् काव्येन अमङ्गलविनाशः। मयूरकविः सूर्यशतकं विलिख्य कुष्ठरोगात् मुक्तो जातः। तथा हि काव्यस्य स्तुति
वाक्यादिभिः अमङ्गलनाशः भवति। काव्यस्य पञ्चमं प्रयोजनं सद्यः परनिर्वृत्तये, सद्यः श्रवणसमम् अनन्तरम् एव परनिर्वृत्तये परमानन्दाय, अर्थात काव्यपठन श्रवणादि काले पाठकः श्रोता परमानन्दभूतं रसस्वादं काव्यचमत्कारं वा अनुभवति। किन्तु यागादिसाधनेन भिक्षादिरूपणेन च विलम्बेन परलोके स्वर्गादिफलं प्राप्नोति। काव्यस्य अंतिमं प्रयोजनं कान्तासम्मिततया उपदेशयुजे, अर्थात काव्यात् उपदेशप्राप्तिः। वेदादि प्रभुतुल्यानि शब्दप्रधानानि शास्त्राणि आदेशदायकानि, पुराणादयः अर्थतात्पर्यवन्तः मित्रतुल्याः, उभयभ्याम् उपदेशः प्राप्यते। सर्वदा तन्मार्गेण जनः न प्रचलति। काव्यं कान्त इव मनोविनोदं विधाय सन्मार्गे परिचालयति। काव्यानि तु कान्तातुल्यानि विभाव अनुभाव व्यभिचारभावात्मकं रसनितं वाक्यं वदन्ति, येन पाठकः सानन्दं तत्परिपालयति। एतेषु षट्सु काव्यप्रयोजनेषु व्यवहारज्ञानम्, उपदेशप्राप्तिः, परनिवृत्तिश्च सहृदयस्य कृते प्रयोजनं। किन्तु यशः, अर्थलाभः, अनर्थनिवारणं च एतत्त्रयं कवेः प्रयोजनं। रसस्वादः आनन्दलाभस्तु कवेः सहृदयस्य च उभयोरेव प्रयोजनं। धन्यवादः।